श्रीशुक्रकवचम् मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतं मक्षमालिनं समस्तशास्त्रार्थविद्धं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोषणाः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा ऊरू मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवतां वरः गुल्फो गुणनिधिः पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः यैदं कवचं दिव्यं पठते श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। इति श्रीब्रह्माण्डपुराणे श्रीशुक्रकवचं सम्पूर्णम्।